पूर्णं पूर्णमदः प्रगीत परमं तत्त्वं मुदान्वेक्षितुं शास्त्रालोचन लोकवेदन गतिं विज्ञायमाने रतः मंत्रोद्घोष प्रफुल्लितः परिमलः यत्संकुले शोभते भाति श्रीयुत सोमनाथ इति पुतो विश्वविद्यालयः। अनेन श्लोकहार्देन परम अतिशयेन प्रणीति विपूर्तिवा इति परंपरा इति शब्दमनुसन्धाय अविच्छिन्नतया भारतीय शास्त्रज्ञान परंपरायाः परिरक्षणे कटिबद्धः श्री सोमनाथ संस्कृत विश्वविद्यालयः एवं अनुसन्धाय एव इमं वर्षं शैक्षणिक गुणोत्कर्ष वर्षम् इति उद्घोषित। तदन्तर्गतं साक्षात्कार धारा इति कार्यक्रमः क्रियान्वितः। अस्यां साक्षात्कार धारायां भवतां समेषां संस्कृत रसिकानां सादरं स्वागतम्। अद्य अस्माकं साक्षात्कार धारायां पौरोहित्य पुराण पंडिताः डॉक्टर पंकज रावल महोदयाः समुपस्थिताः सन्ति। अहं विश्वविद्यालय परिवारतः अत्र भवतां सौहार्दं स्वागतं कुर्मि। भारतीय भूषां परिदधन्तः विलोक्यमानाः इमे अधुनापि गुरुकुल पद्धत्या अध्यापयन्ति। गुजरात राज्य पाठ्यपुस्तक मंडलम् इत्यत्र लेखक समीक्षक विषय संयोजक रूपेण तथा च यूनिवर्सिटी ग्रंथ निर्माण बोर्ड गुजरात इत्यत्र अनुवादक रूपेण सेवारताः सन्ति। मध्य प्रदेश सर्वकारतः विद्वत् सम्मानं तथा च SGVP इति स्वामीनारायण संस्थानेन सारस्वत सम्मानं प्राप्ताः। पुराण प्रज्ञा प्रतिष्ठानम् इत्यत्र संयोजक रूपेण सेवारताः सन्ति। अधुनापि आवश्यकतानुसारं छात्रेभ्यः आर्थिक साहाय्यं ददति। अत्र भवतां स्वागत रूपेण श्लोक पुष्पम् इमं समर्पयामि। पौरोहित्य पुराण शाखिरमणं धर्मानुगम जीवनं शाखा संतति रक्षणानुसरणं पौराण शिक्षादरं श्रीमद्भागवतानुगान रसितं शिष्याभिचिन्तापरं तं श्री पंकज रावलं हृदि नमः छात्र प्रियं शिक्षक। मान्याः अत्र साक्षात्कार धारायां पुनः अहं समोदं स्वागतं कुर्वे। कश्चिद् वस्तुनो दर्शने पक्षद्वयम् अन्तरङ्गं बहिरङ्गं च। अतः अस्यां साक्षात्कार धारायाम् अस्माकं याः बुबोधिशाः सन्ति ताः बहिरङ्गत्वेन लघुत्तर प्रश्न व्याजेन पुनश्च अन्तरङ्गत्वेन प्रश्नोत्तर माध्यमेन अहं प्रस्तौमि। आदौ शीघ्र प्रश्नोत्तरी आरभ्यते। तत्र एकवाक्येन वा एक शब्देन वा उत्तरं देयम्। यज्ञादि कर्मणि धैर्यं श्रीगुरुभ्यो नमः परमावश्यकम्। धर्मानुष्ठानादिषु पूगीफलादिषु चित्रप्रतिमासु वा श्रद्धा परमावश्यकी। पौरोहित्य शास्त्रादिषु विश्वासः दृढविश्वासः। पौरोहित्यादि कर्मसु वैज्ञानिकता दृश्यते न वा पूर्णतया। मंत्रोच्चारस्य मानसिके स्वास्थ्ये प्रभावो वर्तते न वा पूर्णतया। नित्यादि कर्मणः प्रभावः कथम् अनुभूयते? स तु दीर्घकाल नैरन्तर्य सत्कारा सेवितो दृढभूमिः दीर्घकालेन अनुष्ठानं विधीयते चेदनुभूयते। नित्यादि कर्मभिः बुद्धौ परमात्मा प्रतीतिः जायते न वा अनुभूतेः अयं विषयः। पुराणानां प्रामाण्यमस्ति न वा पूर्णतया अस्ति। सद्गुणाः सर्वथा अपेक्षन्ते एव। पुरोहितस्य जीवने कः प्राथमिकः गुणः अपेक्षते? प्रश्ने एव उत्तरं वर्तते। आदौ एव अन्यस्य हितमिच्छति इति पुरोहितः। एवं च यदि तपस्वी अस्ति चेत् वरम्। धन्यवादः गुरुः। अधुना एतम् अनुसृत्य एव केचन प्रश्नाः सन्ति। अस्माकं सर्वेषां सामान्य प्रत्ययः यद् पौरोहित्यादि कर्मसु अत्र भवतां विशिष्टा दृष्टिः वर्तते। सामान्यतया एवमेव वक्तुं शक्यते यद् बटुकेन कर्मकाण्डम् अधीतं चेत् संस्कृतम् अधीतं पूर्णं। परन्तु का सा विशिष्टा दृष्टिः इति कृपया प्रकाशयतु। उत्तमः प्रश्नः। वेदानां त्रयः विषयाः कर्मभागः ज्ञानभागः उपासनाभागः। त्रिषु भागेषु वैज्ञानिकत्वम् अस्ति इति कृत्वा कर्मविज्ञानं ज्ञानविज्ञानम् उपासनाविज्ञानं च वर्तते। वेदेषु निर्दिष्टाः विषयाः पुराणेषु भगवता वेदव्यासेन विस्तृताः सन्ति इति कृत्वा इदमपि वक्तुं शक्यते यद् वेदानां भाष्यं पुराणानि सन्ति। अतः कर्मणः यद् वैशिष्ट्यमस्ति तद् विशेषतः विविधासु क्रियासु न्यासेषु मुद्रासु इदम् एकं विशिष्टं विज्ञानं निहितं वर्तते इति कृत्वा कर्मकाण्डे समये समये विविधाः मुद्राः सन्ति। अंकुशमुद्रया सूर्यमण्डलात् सर्वाणि तीर्थानि न्यावाह्य एवं च अवनीकृतजानुमण्डल कमलमुकुलसदृशस्यादाय दक्षिणेन पाणिना ताम्रपूर्णकलशं धारयित्वा वदेत् अभिषेके पत्नी वामतः। एवं प्रकारेण हृदयाय नमः एवं च विविधाः याः मुद्राः सन्ति तासु मुद्रासु तेषु न्यासेषु एकं विशिष्टं विज्ञानं निहितमस्ति इति कृत्वा कर्मकाण्डं कर्तुं यः आगच्छति एवं च यः कर्मकाण्डं कारयति सः यजमानः सश्रद्धः यदि कर्मणि उपविशति चेत् कर्ममार्गः एकः तादृशः मार्गः अस्ति यस्य फलं कदाचित् कालक्रमेण लभ्यते। तथापि अस्माकं पूर्वजैः विद्वद्भिः तथा उक्तं वर्तते यत् कर्मनिष्ठा तदाग्नेया यदा चित्तं प्रसीद। कर्मकाण्डं कश्चित् विद्वान् कारयति, कश्चित् पुरोहितः कारयति, कश्चित् यजमान् स्वपत्न्या सह स्वपरिवारेण सह यदि करोति कर्मणान्ते यदि तस्य चित्तं प्रसन्नमस्ति चेत् तदेव कर्मणः प्रथमं फलं वर्तते इति कृत्वा कर्मनिष्ठा तदाग्नेया कर्मणि निष्ठा अस्ति एवं च यदि चित्तं प्रसन्नमस्ति
चेत् कर्मणः तदेव प्रथमं फलं वर्तते। अतः कर्मकाण्डः बहु महत्त्वपूर्णः भागः वर्तते। कारणं वेदेषु सर्वाधिकमन्त्राः कर्मकाण्डविषये सन्ति, न तु ज्ञानकाण्डविषये, न तु उपासनाकाण्ड। मीमांसासमादरः एव कर्मकाण्डम् अधिकृत्य एव तत्र। निश्चयेन क्रियामार्गः अस्ति वेदस्य, क्रियामार्गः कर्मकाण्डः। सत्यं। तर्हि बटुकेन कया दृष्ट्या अधीतव्यं भवति? गुरुशिष्यपरम्परया यदि पठति, कर्मकाण्डे न केवलं मन्त्राः अपि तु पुराणोक्तश्लोकाः अपि सन्ति। ऋषिभिः मुनिभिः यः एकः क्रमः निर्धारितः, पुण्यः वाचनमस्ति वा, गणेशपूजनमस्ति वा, नवचण्डीयागाख्यः भागः अस्ति वा, यत्किमपि कर्म, तस्य कर्मणः यः एकः क्रमः निर्धारितः, तस्य क्रमस्य किं वैशिष्ट्यमस्ति, तादृशं ज्ञात्वा यदि कश्चित् विद्वान् बटुः पठति, एवं च कश्चित् समर्थः गुरुः पाठयति, एवं च अग्रे गत्वा स एव बटुकः समाजं संसारं च गत्वा यजमानम् उद्दिश्य यदि पूर्णतया बोधयति, तत्तद् रहस्यं श्रावयति चेत् अयं संसारः, अयं समाजः अपि सश्रद्धम् इदं कर्म कारयति। एवं च समाजे कर्मणः एका विशिष्टा प्रतिष्ठा भवति। अधुना एव उक्तवन्तः तादृशा विशिष्टा दृष्टिः यदा समाजेपि प्रकटयन्ति चेत् किंवा प्रकाशयिष्यन्ति चेत् तदेव सम्यक् भविष्यति। लोकानां कृतेपि समाजेपि तस्य समादरः भवति, अपि च कर्मकाण्डं प्रति श्रद्धा विशेषा अभिवर्धते इति अपि वक्तुं शक्यते। द्वितीयः प्रश्नः, यद् पुराणानां भारतीयज्ञानपरम्परायां किं स्थानं? पुनः अत्र प्रश्ने एव उत्तरं, उत्कृष्टं स्थानं। पुराणानि सन्ति इति कृत्वा एव इदानीं समाजः सुशिक्षितः, धार्मिकः, आस्थावान् प्रतीयते। मन्दिराणि सन्ति, तीर्थस्थानानि सन्ति, साधवः, महापुरुषाः सन्ति। एतेषां सर्वेषां किं किं लक्षणं, किं दायित्वं, तत् सर्वं पुराणेषु तत्र भगवता वेदव्यासेन निर्दिष्टं। तेन कारणेन अस्माकं वृक्षेषु अपि एकः विशिष्टः भावः, गोषु एकः विशिष्टः भावः, सत्सु महापुरुषेषु एकः विशिष्टः भावः, गुरुचरणयोः विशिष्टः एकः अनुरागः, शास्त्रेषु एका दृढा भक्तिः, मन्दिरेषु अस्माकम् आस्था। एतेषां सर्वेषां माहात्म्यं यदि कुत्रचित् निर्दिष्टमस्ति चेत् तत् सर्वं पुराणेषु निर्दिष्टं वर्तते। यदि एकवारम् अस्माभिः कल्पना क्रियते, यदि पुराणानि न स्युः चेत् समाजः कीदृशः स्यात् चेत् तद् भयभीतम् एकं वातावरणं कदाचित् भविष्यति। तेन पुराणैः एव अयं समाजः इदानीम् आस्थावान्, धर्मवान्, निष्ठावान् च वर्तते इति मम अनुभवः। किञ्चित् विशदतया यदा वाक्यद्वयेन वाक्यत्रयेन यदा वक्तुं उत्तमः प्रश्नः। पुनश्च उत्तमा इयं जिज्ञासा। वेदेषु यद् निर्दिष्टमस्ति तत् प्रायः समासरूपेण निर्दिष्टं। वेदस्य यदा अस्माभिः लक्षणं श्रूयते चेत् अस्माभिः श्रूयते यद् अपौरुषेयं वाक्यं वेद। पुराणविषये यदा परिचयः प्राप्तव्यः भवति चेत् पौरुषेयं वाक्यं पुराणम् इति अस्माभिः श्रूयते, पठ्यते। वेदेषु यदुक्तं सत्यं वद, पुराणेषु सत्यस्य महिमानं ज्ञापयितुं बह्व्यः कथाः भगवता वेदव्यासेन श्राविताः, उल्लिखिताः, उट्टङ्किताः। ताः कथाः श्रुत्वा समाजे विविधानि उदाहरणानि अस्माभिः समुपलभ्यन्ते। उदाहरणं सम्प्राप्य कश्चित् जनः प्रेरितः भवति। सत्येन केन किं लब्धम् इति कथया यदि कश्चित् कथयति चेत् सः विचारयति, इदानीं मयापि स्वजीवने सत्यं स्थापनीयम्। धर्मं चर इति वेदेन उक्तं, किन्तु धर्मराज युधिष्ठिरः कया रीत्या स्वजीवनं यापितवान्, धर्माचरणेन किं भवति, पुनः एकवारं गतं हस्तिनापुरराज्यं धर्मपालनेन आगतम् इति धर्मस्य एकः विशिष्टः महिमा तत्र भगवता वेदव्यासेन कथया वर्णितः। आचार्यदेवो भव इति अस्माभिः वेदेषु पठ्यते, किन्तु पुराणेषु ताः बह्व्यः कथाः सन्ति यत्र कश्चिदेकः समर्थः गुरुः अस्ति, आचार्यरूपेण विराजितः वर्तते, एवं च तस्य बहवः शिष्याः सन्ति। गुरुसेवया ते किं किं प्राप्नुवन्ति तस्य विविधानि उदाहरणानि तत्र निर्दिष्टानि सन्ति इति कृत्वा छात्राः प्रेरिताः भवन्ति यद् अस्माभिरपि एवं प्रकारेण सेवा कर्तव्या भवति। मातृदेवो भव, पितृदेवो भव, अतिथिदेवो भव, एतानि वाक्यानि सन्ति, वेदवचनानि सन्ति, किन्तु तेषां वचनानां विस्तारः पुराणेषु दृश्यते इति कृत्वा तत्र एकः विशिष्टः भावः अस्माकं हृदि जायते पुराणानि प्रति। अतः लोकप्रमाणं, शास्त्रप्रमाणं, अन्तःकरणप्रमाणमपि भवति इति वक्तुं शक्यते अनेन। निश्चयेन। अस्यैव प्रश्नस्य विस्ताररूपेण तार्तीयः प्रश्नः वर्तते। पुराणानां मानवसमाजनिर्माणे किंवा मानवतानिर्माणे का प्रासङ्गिकता? वर्यानेष्यते प्रश्नः। पुनरेकवारं पुराणस्य इयं परम्परा वर्तते। कश्चिदेकः तादृशः प्रश्नः भवति यस्य प्रश्नस्य उत्तरं समाजकल्याणाय भवति चेत् सः प्रश्नः वरीयान् अस्ति, श्रेष्ठः। समाजनिर्माणे पुराणानां का भूमिका, का च प्रासङ्गिकता
एतद् अस्माभिः यदि वक्तव्यमस्ति चेत् समाजे इदानीं विविधेषु पुराणेषु कथाः भवन्ति। शिवपुराणविषयिकी कथा, देवी भागवत विषये कथा, श्रीमद्भागवत महापुराणस्य कथा, मरणोत्तरम् अस्माभिः गरुडपुराणं पठ्यते। यत् किन्तु मरणादौ यदि गरुडपुराणं पठ्यते चेत् सः जीवः प्रेम्णा गच्छति। गमनावसरे तेन या पीडा अनुभूयते, एकः मोहः तस्य हृदि यः वर्तते, तेन कारणेन मरणासन्नः सः जीवः पीडितः भवति। किन्तु आदौ एव यदि सः श्रीमद्भगवद्गीतां पठति एवं च गरुडपुराणं पठति चेत् सहजतया मृत्युः कथं भवति तदपि ज्ञातुं शक्नोति। अतः जीवनस्य कौशल्यं, जीवनस्य व्यवहाराः, जीवनस्य किं महत्त्वं रहस्यं च अस्ति तत् सर्वं ज्ञातुं पुराणानि सन्ति। अतः इदानीं काले जनाः विविधपद्धत्या मरणासन्नाः भवन्ति। तेषां मरणं बहु क्लिष्टकरं भवति। केचन आत्महत्यां कुर्वन्ति। किमर्थं? पुराणानि न पठितानि। जीवनं जीवितुं न जानाति इति कृत्वा मरणमपि न जानाति। जीवनोपायाः पुराणेषु निर्दिष्टाः सन्ति इति कृत्वा पुराणानि यदि पठितानि सन्ति चेत् कश्चित् मरणाय विचारं करोति चेत् सः पुनः स्मरिष्यति, ओ मया एतत् पुराणं श्रुतमस्ति, तत्र जीवनपथप्रदर्शकानि इमानि उदाहरणानि मया पठितानि सन्ति, मयापि एकः अवसरः स्वस्मै देयः भवति, इतोपि मया एकः अवसरः प्राप्तव्यः वर्तते, इतोपि एतावती सृष्टिः वर्तते, अतः कुत्रचित् मम उपायः कुत्रचित् निर्दिष्टः स्यात्, मया अन्वेषणीयः अस्ति। एवं प्रकारेण तस्य हृदि एका जिजीविषा आगमिष्यति। जिजीविषा आगमिष्यति चेत् सः प्रेरणात्मकं जीवनं जीविष्यति। अतः पुराणानि तत्र पदे पदे, प्रसङ्गे प्रसङ्गे, समये समये तथा विधानि उदाहरणानि प्रयच्छन्ति, यैः उदाहरणैः समाजः सुस्थिरः भवति। अतः मानवसमाजस्य गैड्लैन् किंवा मैन्युअल कार्ड इति वक्तुं शक्यते। सत्यं। कश्चित् एकः जनः यानं क्रीणाति चेत् यानेन सह एका पुस्तिका आगच्छति यत् इत्थं यानं चालनीयं। तद्वत् भगवता अपि यदा मानवजीवनं दत्तं, मानवाय जीवनं दत्तं, तस्मिन् समये पुराणानि, वेदाः, उपनिषदः, स्मृतयः, एते सर्वेपि ग्रन्थाः तत्र गैड्लैन् रूपेण, मार्गदर्शकरूपेण प्रदत्ताः सन्ति। किन्तु यथा मनुष्यः दूरदर्शनं नूतनम् आनयति, यन्त्रम् आनयति, जङ्गमदूरवाणी यन्त्रम् आनयति, चतुश्चक्रिकाम् आनयति, तथापि तेन यानेन सह या मार्गदर्शिका आगता तां मार्गदर्शिकां न पठति, तद्वत् मानवः इमामपि मार्गदर्शिकां न पठति इति कृत्वा सः दुःखितः। सुखस्य उपायः रहस्यं च यदा वेदनीयं स्यात् चेत् तदा पुराणम् एव आश्रयणीयम् इति। अत एव पुराणेषु उक्तं वर्तते यत् सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः। सर्वेषां सुखीजीवनस्य कल्पना यदि कृता अस्ति चेत् तत्र सः तु आगमिष्यति एव, स्वयं तु आगमिष्यति एव। सर्वेषां सुखविषये कल्पनां करोति, सः स्वस्य दुःखस्य कल्पनां कथं कर्तुं शक्नुयात्? अन्तिमः प्रश्नः, अस्माकम् अन्तिमः प्रश्नः, पुराणानाम् ऐतिह्यं वर्तते न वा? वर्तते एव। कारणं मम विषयः यः अस्ति अध्यापनस्य विषयः, अतः विषयः वर्तते पुराणेतिहासः। पुराणत्वेन अस्माभिः 18 पुराणानाम्, उपपुराणानाम्, औपपुराणानां च सङ्कलनं, पठनं च क्रियते। तद्वत् इतिहासरूपेण अस्माभिः रामायणमहाभारतयोः अध्ययनम्, अध्यापनं च क्रियते। पुराणानि अर्थात् यत्र त्रयः कालाः निर्दिष्टाः सन्ति। भूतकालस्यापि चर्चा वर्तते, वर्तमानकाले अपि तत्र उपादेयता अस्ति, एवं च भविष्यत्काले मार्गदर्शकरूपाणि इमानि पुराणानि सन्ति, तथा पुराणानि सन्ति। किन्तु इतिहासविषये यदा अस्माभिः चर्चा क्रियते तदानीं तत्र भूतकालस्यैव दर्शनं भवति। इति आस, एवं प्रकारेण आसीत्। तर्हि भूतकालस्य ज्ञानं एतदर्थम् आवश्यकं यत् भूतकालात् अपि पठित्वा अस्माभिः अग्रे जीवनं यापनीयं। मया भूतकालात् इयं प्रेरणा प्राप्ता। रामचन्द्रस्य भूतकालः पठितः, श्रीकृष्णचन्द्रस्य भूतकालः पठितः, सत्यवादी हरिश्चन्द्रस्य भूतकालः पठितः, पाण्डवानां भूतकालः पठितः। तेन कारणेन मया इयं प्रेरणा प्राप्ता। अतः ऐतिह्यम् एतदर्थं महत्त्वपूर्णं वर्तते यत् भूतकालस्य ज्ञानं लब्ध्वा मया मम भविष्यं निर्मातव्यमस्ति। अतः ऐतिह्यम् आवश्यकम्। अतः भूतकालः आवश्यकः, यस्य अध्ययनेन, यस्य ज्ञानेन वर्तमाने स्थितः युवा पुरुषः अग्रे गत्वा स्वभविष्यं सुचारुतया सुन्दरं कृत्वा समाजाय प्रदास्यति। इदमस्ति ऐतिह्यं पुराणानां। न केवलं भूतकालः, अपि तु भविष्यत्कालीनानि अपि पुराणानि सन्ति। अतः ऐतिह्यं तु अस्माभिः रक्षणीयं। यदि अस्माकम् इतिहासस्य वयं रक्षणं न कुर्मः चेत् के करिष्यन्ति? कारणं तत्रापि शिक्षाः निर्दिष्टाः सन्ति, दीक्षाः निर्दिष्टाः सन्ति, विविधजीवनोपायाः निर्दिष्टाः सन्ति, जीवनस्य विविधाः पद्धत्यः निर्दिष्टाः सन्ति, जीवनकलाः तत्र निर्दिष्टाः सन्ति। इति कृत्वा इदम् ऐतिह्यम् अस्ति, निर्विवादिततया वक्तुं शक्यते। भगवतः वेदव्यासस्य इयं वाणी अस्ति, अतः अस्माभिः सदा सर्वथा आदरणीया एव वर्तते। धन्यवादः गुरुः। जय सोमनाथ। जय सोमनाथ।